नमस्कार। संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठ में हम आत्मनेपदी धातुओं के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी हम आत्मनेपदी धातुओं के बारे में विस्तृत जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतनपाठे आत्मनेपदी धातूनां लट्लकाररूपाणि तेषां प्रयोगं च ज्ञातवन्तः। यथा नगरे आपणः विद्यते, हारे नीलमणिः शोभते, शिशुः एधते, रात्रौ नक्षत्राणि प्रकाशन्ते। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। भवती आरम्भं करोतु। पिपीलिका म्रियते। पादपेषु पुष्पाणि शोभन्ते। आकाशे नक्षत्राणि शोभन्ते। आकाशे सौदामिनी विद्योतते। कष्टम् एधते। बालकः वर्धते। एषा लज्जते। शिष्यः शिक्षते। सः कष्टं न सहते। गौरी कासते। भक्तः प्रार्थयते। समीचीनम्। वृक्षः कम्पते। इदानीम् अहं कानिचन वाक्यानि वदामि, सावधानेन शृण्वन्तु। सस्यं वृक्षरूपेण एधिष्यते। आगामिषु वर्षेषु भारतस्य शक्तिः वर्धिष्यते। एषा युवतिः स्पर्धायां स्पर्धिष्यते। एदिष्यते, वर्धिष्यते, स्पर्धिष्यते इत्येतानि रूपाणि आत्मनेपदी धातोः लृट्लकारस्य रूपाणि। एतानि रूपाणि कथं भवन्ति? एतेषां प्रयोगः वाक्ये कथं करणीयः इति अस्मिन् अवसरे जानीमः। इदानीम् एकस्य आत्मनेपदी धातोः लृट्लकारस्य रूपाणि कानि भवन्ति? अहं दर्शयामि, अहं वदामि, भवन्तः अनुवदन्तु। कम्पिष्यते, कम्पिष्येते, कम्पिष्यन्ते। कम्पिष्यते, कम्पिष्येते, कम्पिष्यन्ते। कम्पिष्यसे, कम्पिष्येथे, कम्पिष्यध्वे। कम्पिष्यसे, कम्पिष्येथे, कम्पिष्यध्वे। कम्पिष्ये, कम्पिष्यावहे, कम्पिष्यामहे। कम्पिष्ये, कम्पिष्यामहे, कम्पिष्यामहे। इदानीम् एधधातोः लृट्लकारस्य रूपाणि एतेन क्रमेण वदामः। यथा एधिष्यते, एधिष्येते, एधिष्यन्ते। एधिष्यते, एधिष्येते, एधिष्यन्ते। एधिष्यसे, एधिष्येथे, एधिष्यध्वे। एधिष्यसे, एधिष्येथे, एधिष्यन्ते। एधिष्ये, एधिष्यावहे, एधिष्यामहे। एधिष्ये, एधिष्यावहे, एधिष्यामहे। इदानीं स्पर्धधातोः लृट् रूपाणि भवन्तः वदन्तु। स्पर्धिष्यते, स्पर्धिष्येते, स्पर्धिष्यन्ते। स्पर्धिष्यसे, स्पर्धिष्येथे, स्पर्धिष्यद्वे। स्पर्धिष्ये,
स्पर्धिष्यामहे स्पर्धिष्यामहे वर्धिष्यते, कंपिष्यते, एधिष्यते इत्यादि लिट लकार के रूप हैं। आत्मनेपदी धातु के लिट लकार के 9 रूप कैसे होते हैं यह अभी तक आपने देखा। एतेषां वाक्ये प्रयोगः कथम् इति पश्यामः। अहं कानिचन वाक्यानि वदामि। वृष्ट्यां सस्यानि वर्धिष्यन्ते, आकाशे पक्षिणः दयिष्यन्ते। भारते सर्वेपि संस्कृतेन संभाषिष्यन्ते। शिशवः वर्धिष्यन्ते। महिले वातायनात् वीक्षिष्येते। अहं सत्कार्यं करिष्ये। वयं सत्कार्याणि करिष्यामहे। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। भवान् वदतु। त्वं कुत्र वर्तिष्यसे? करिष्ये वचनं तव। तौ इतः पलायिष्येते। वयं स्पर्धिष्यामहे। वयं संस्कृतं पठित्वा मोदिष्यामहे। समीचीनम्। रुग्णाः औषधं सेविष्यन्ते। आवां लज्जिष्यावहे। वृक्षौ कंपिष्येते। संस्कृतकार्याणि वर्धिष्यन्ते। वयं शान्ताः वर्तिष्यामहे। चोरः भीत्या पलायिष्यते। अहं संस्कृतेन एव भाषिष्ये। लिट लकार के रूपों का वाक्यों में प्रयोग कैसे करना है यह इन उदाहरणों के माध्यम से स्पष्ट हुआ होगा। इदानीम् अहं लट्लकाररूपसहितं वाक्यं वदामि। भवन्तः लृटि परिवर्त्य तानि वाक्यानि वदन्तु। यथा वृक्षः वर्धते, वृक्षः वर्धिष्यते। शिशुः एधते, शिशुः एधिष्यते। वृक्षौ कंपेते, वृक्षौ कंपिष्येते। एवं प्रकारेण भवन्तः परिवर्तयन्तु। छात्राः मोदन्ते, छात्राः मोदिष्यन्ते। बालकः वन्दते, बालकः वन्दिष्यते। अहं नगरे वर्ते, अहं नगरे वर्तिष्ये। निर्धनः कामयते, निर्धनः कामिष्यते। निर्धनः कामयिष्यते। पुनः वदन्तु। निर्धनः कामयिष्यते। शिष्यः शिक्षते, शिष्यः शिक्षिष्यते। एषा लज्जते, एषा लज्जिष्यते। गौरी भाषते, गौरी भाषिष्यते। कर्मकरः सेवते, कर्मकरः सेविष्यते। सस्यं वर्धते, सस्यं वर्धिष्यते। सस्यानि वर्धन्ते, सस्यानि वर्धिष्यन्ते। वयं संस्कृतेन भाषामहे, वयं संस्कृतेन भाषामहे भाषिष्यामहे। भाषिष्यामहे। कष्टम् एधते, कष्टम् एदिष्यते। सुखानि वर्धन्ते, सुखानि वर्धिष्यन्ते। अहं वर्ते, अहं वर्तिष्ये। अहं वर्तिष्ये। अहं वर्धिष्ये। आत्मनेपदी धातोः लृटिरूपाणि अपि भवन्तः ज्ञातवन्तः। तेषां
प्रयोगमपि ज्ञातवन्तः। आत्मनेपदी धातुओं का वर्तमान काल से भूतकाल में परिवर्तन करने का अभ्यास अभी तक आपने देखा। इदानीम् अहं कानिचन वाक्यानि वदामि। कस्मिंश्चित् ग्रामे कश्चन सन्यासी अवर्तत। श्रीरामं दृष्ट्वा सीता अलज्जत। चोरः भयेन अकम्पत। सः शीघ्रं पलायत। एतानि रूपाणि आत्मनेपदिनः लङि रूपाणि। अत्र अवर्तत, अकम्पत, अलज्जत एतेषु रूपेषु अकारः श्रूयते। यथा लटि कंपते, लङि अकम्पत, लज्जते अलज्जत, वर्तते अवर्तत। इदानीम् अहं लटि रूपाणि वदामि, भवन्तः लङि परिवर्त्य तानि रूपाणि वदन्तु। वदन्ति वा? अस्तु, वदामः। सेवते, सेवता, वर्तते, अवर्तत, स्पर्धते, अस्पर्धत, कंपते, अकम्पत, विद्यते, अविद्यत, लज्जते, अलज्जत, मन्यते, अमन्यत, याचते, अयाचत, भासते, अभासत, म्रियते, अम्रियत, रमते, अरमत, भाषते, अभाषत। इदानीम् एकस्य आत्मनेपदी धातोः लङि रूपाणि कथं भवन्ति इति पश्यामः। कम्पधातोः रूपाणि अत्र सन्ति। इदानीम् अहम् एतानि रूपाणि वाचयामि, भवन्तः सर्वेपि वदन्तु। अकम्पत, अकम्पेताम्, अकम्पन्त, अकम्पत, अकम्पेताम्, अकम्पन्त, अकम्पथाः, अकम्पेथाम्, अकम्पध्वम्, अकम्पथाः, अकम्पेताम्, अकम्पध्वम्, अकम्पे, अकम्पावहि, अकम्पामहि, अकम्पे, अकम्पावहि, अकम्पामहि। समीचीनम्। इदानीं लज्जधातोः एतेन क्रमेण सर्वाणि रूपाणि वदामः। अलज्जत, अलज्जेताम्, अलज्जन्त, अलज्जत, अलज्जेताम्, अलज्जन्त, अलज्जथाः, अलज्जेथाम्, अलज्जध्वम्, अलज्जेताः, अलज्जेताम्, अलज्जध्वम्, अलज्जे, अलज्जावहि, अलज्जामहि, अलज्जे, अलज्जामहि, अलज्जामहि। समीचीनम्। भवन्तः इदानीं रूपाणि सम्यक् ज्ञातवन्तः। इदानीं भवतां मध्ये एकः, एका वा यस्य कस्यापि धातोः नवरूपाणि अपि वदति वा? अस्तु, अहं वदामि। वदतु। अवर्तत, अवर्तेताम्, अवर्तन्त, अवर्तताः, अवर्तेताम्, अवर्तद्वम्, अवर्ते, अवर्तावहि, अवर्तामहि। भवान् वदतु। अन्यस्य धातोः रूपाणि वदतु। अभाषत, अभाषेताम्, अभाषन्त, अभाषथाः, अभाषेथाम्, अभाषध्वम्, अभाषे, अभाषावहि, अभाषामहि। समीचीनम्।
भवन्तः आत्मनेपदिनः लङि रूपाणि सम्यक् ज्ञातवन्तः। एतेषां रूपाणां वाक्ये प्रयोगः कथं करणीयः इति अग्रिमेषु पाठेषु ज्ञास्यामः। आप जानते ही हैं कि भूतकाल के अर्थ में लंग लकार का प्रयोग किया जाता है। आत्मनेपदी धातु के लंग लकार में अवर्तत, अमन्यत, अकंपत इत्यादि रूप बनते हैं। लंग लकार के 9 रूपों का परिचय अभी तक आपने प्राप्त किया और इन रूपों का वाक्यों में प्रयोग कैसे किया जाता है यह भी अभी तक आपने देखा। वयमिदानीम् एकं सुभाषितं शृणुमः। शिक्षाक्षयं गच्छति कालपर्ययात् सुबद्धमूला निपतन्ति पादपाः जलं जलस्थानगतं च शुष्यति जलं जलस्थानगतं च शुष्यति हुतं च दत्तं च तथैव तिष्ठति हुतं च दत्तं च तथैव तिष्ठति। शिक्षाक्षयं गच्छति कालपर्ययात् सुबद्धमूलाः निपतन्ति पादपाः जलं जलस्थानगतं च शुष्यति हुतं च दत्तं च तथैव तिष्ठति हुतं च दत्तं च तथैव तिष्ठति। श्रुतस्य सुभाषितस्य तात्पर्यम् एवमस्ति। समीचीनतया शिक्षणं दत्तं चेतपि गच्छता कालेन तत् शिक्षणं नाशं याति। वृक्षाः बहुकालं जीवन्तु इति सुबद्धमूलाः क्रियन्ते। ते च वृक्षाः गच्छता कालेन निपतन्ति एव। जलस्य संग्रहणं भवतु इति जलस्थाने तस्य संग्रहणं क्रियते, तथापि तज्जलं गच्छता कालेन शुष्यति एव। किन्तु होमरूपेण यत् समर्पितं दानरूपेण यत् दत्तं तद्वयमेव चिरकालं तिष्ठति। सुभाषित का अर्थ समय अनुसार अर्थात समय की गति के साथ शिक्षा भी क्षीणता को प्राप्त हो जाती है और सुदृढ़ जड़ वाले पेड़ भी प्राकृतिक कारणों से गिर जाते हैं। जल से परिपूर्ण तड़ाग आदि भी सूख जाते हैं, परंतु याग आदि में होम के रूप में जो दिया जाता है और दान उनका कभी भी नाश नहीं होता, वे सर्वदा शाश्वत रहते हैं। अहमिदानीम् एकां कथां वदामि। कस्मिंश्चित् कुटुम्बे 2 भ्रातरौ आस्ताम्। तयोः पिता मद्यपानं करोति स्म। सः प्रतिदिनं पीत्वा गृहम् आगत्य पत्नीं ताडयति स्म। कालः गतः, 2 अपि ज्येष्ठौ जातौ। तयोः अन्यतमः उच्चशिक्षां प्राप्य उच्चां पदवीं प्राप्तवान्। अपरस्तु
अध्ययने अनासक्तः सन् अनुचितानि कार्याणि कुर्वन् चौर्यकार्यम् आरब्धवान्। कदाचित् सः चौर्यसमये बद्धः सन् कारागारं प्रविष्टवान्। कुटुम्बपरिसरः व्यक्तिजीवने कथं प्रभावं जनयति इति एकः पत्रकारः अधीते स्म। सः एतयोः भ्रात्रोः विषये वार्तां श्रुतवान्। सः पत्रकारः कारागारं गत्वा एतं पृष्टवान्, भोः, भवान् किमर्थम् अध्ययनं न कृतवान्? किमर्थम् एवं चौर्यकार्यम् आरब्धवान् इति। तदा सः तरुणः उक्तवान्, मम कुटुम्बे सर्वदा अशान्तिः अस्ति, कलहः अस्ति। एतेन कारणेन अहम् अध्ययनं न कृतवान्। मम अध्ययने आसक्तिः न आसीत्। अतः अनुचितानि कार्याणि कुर्वन् अहं चौर्यसमये बद्धः अस्मि इति। एतत् श्रुत्वा पत्रकारः तस्य भ्रातुः समीपं गतवान्। तं पृष्टवान्, भोः, भवतः सफलतायाः रहस्यं किम् इति। भ्राता उक्तवान्, मम सफलतायाः कारणं तु मम पिता एव। सर्वदा मम गृहे उच्चैः कलहः भवति स्म। मद्यपानं कृत्वा मम पिता सर्वान् ताडयति स्म। एतत् सर्वं दृष्ट्वा अहं चिन्तितवान् यत् मया स्वीये जीवने एवं न भवितव्यम् इति। अतः अहं सर्वाः बाधाः अविगणय्य अध्ययने एव निरतः अभवम्। अतः इदानीम् एतादृशीम् उच्चां पदवीं प्राप्तवान् अस्मि इति। एतत् श्रुत्वा पत्रकारः अचिन्तयत् यत् यथा भावः तथा फलम् इति। कथायाः अर्थं ज्ञातवन्तः किल? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ यह पाठ यहीं पर समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।